यो नमो नमः। ध्यानम् आवाहयामि स्थापयामि पूजयामि। ॐ अपवित्रः अपवित्रः अपवित्रो वा सर्वावस्थानितोऽपि वा स्मरेत् पुण्डरीकाक्षं समाह्यभ्यन्तराचुति। ॐ पुण्डरीकाक्षापदां। সরি হ্যাঁ না ইয়ে গেল দরকার নেই, ঠিক আছে। এই Hari Om Vishnu Om Vishnu. यजमानस्य सपरिवारस्य सर्वस्य सर्वस्य सर्वनाथ अत्र दिवसे लब्धोपचार पूजनं च करिष्ये। ओम नमः। ओम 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 सूर्यादि नवग्रह देवताभ्यो नमो नमः। ध्यानम् आवाहयामि स्थापयामि पूजयामि। ओम सूर्यादि नवग्रह देवताभ्यो नमो नमः। ओम श्री महागणाधिपतये नमः। समर्पयामि। कक्ष्यावाय धूमान्ते प्रत्यक्ष दीपं दर्शयामि। दीपन्ते हस्तौ प्रक्षाल्य नैवेद्यं निवेदयामि। ओम नाभ्यासि एक एक लगाते जाओ। ओम नाभ्यासि ओम अस्यैः प्राणाः बोलो बड़े भगवान की जय। ओम गणानां त्वा गणपतिं भवामहे प्रियाणां त्वा प्रियपतिं भवामहे त्वमजासि गर्भधम्म। ओम मृत्युसुतसहिताय श्रीमन्महागणाधिपतये नमो नमः। ध्यानं पुष्पासनं समर्पयामि पूजयामि। ओम श्रीमन्महागणाधिपतये नमो नमः। पादयोः पाद्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। मुखे आत्मनीयं जलं समर्पयामि। सर्वाङ्गे अस्नानीयं अस्नानाङ्गे पञ्चाभिषेकम्। ओम नद्याः सरस्वती नद्यन्ति सर्वोपसः सरस्वती पञ्चधासु देशे पवित्रे पञ्चाभिषेकं समर्पयामि। पञ्चाभिषेकं वस्त्रोपसनं समर्पयामि। ओम पुष्पमालां प्रतिगृह्यताम्। ओम काण्डा काण्डा प्ररोहन्ते परसः परपस्परे एवानो पूर्वे प्रथम सहस्रेण सनेन दुर्वान्। ओम श्रीमन्महागणाधिपतये ओम श्रीमन्महागणाधिपतये नमो नमः। दुर्वान् पुराण समर्पयामि। ओम पुष्प।